मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। समानाधिकरणसमासे वयं वर्तामहे। समानाधिकरणसमासे इदं सूत्रं चतुष्पादो गर्भिण्या इति। चतुष्पादः गर्भिण्या इति द्विपदं सूत्रं। चतुष्पादः गर्भिण्या इति द्विपदं सूत्रं। पदच्छेदः चतुष्पादः गर्भिण्या इति। चतुष्पादः इति प्रथमा विभक्ति बहुवचनं। गर्भिण्या इति गर्भिणी इति शब्दस्य तृतीया विभक्ति एकवचनं। चतुष्पात् इत्यत्र चत्वारः पादाः यस्य सः चतुष्पाद् ते चतुष्पादः इति। अत्र अनेकमन्यपदार्थे इति सूत्रेण बहुव्रीहिसमासः। तदनन्तरं एवं वक्तव्यं, चत्वारः पादाः यस्य सः चतुष्पादः इति। अनेकमन्यपदार्थे इति सूत्रेण अत्र समासः। चतुष्पादः इति प्रथमा बहुवचनं न, प्रथमा एकवचनं। पादस्य लोपो अहस्त्यादिभ्यः इति सूत्रेण विधीयमानः समासान्तः लोपः विकल्पेन, अतः अत्र न भवति। यदि लोपः भवति चतुष्पाद एवमेवं सम्यक् अस्ति। चतुष्पादः इति प्रथमा विभक्ति बहुवचनं। चत्वारः पादाः यस्य सः चतुष्पात्, चतुष्पादौ चतुष्पादः इति। द्विपाद् द्विपादौ द्विपादः इतिवत् प्रथमा विभक्ति बहुवचनमेव। पादस्य लोपो अहस्त्यादिभ्यः इत्यनेन तत्र समासान्तः लोपः भवति, अतः चतुष्पाद् इति प्रातिपदिकम्। सः सुपा इति सूत्रमनुवर्तते। विभाषा तत्पुरुषः इति च अधिक्रियते। समानाधिकरणेन इति अनुवर्तते। पोटा युवतिस्तोककतिपयगृष्टिधेनुवशावेहद्बष्केणी प्रवक्तृश्रोत्रियाध्यापक धूर्तेर्जातिः इति सूत्रात् जातिः इति अनुवर्तते। एवञ्च अस्य सूत्रस्य अर्थः चतुष्पाज्जातिवाचिनः गर्भिणी शब्देन सह प्राग्वत्। चतुष्पाज्जातिवाचिनः गर्भिणी इति शब्देन समस्यन्ते। सः समानाधिकरणसमासः, सः तत्पुरुषसंज्ञकः भवति इति। उदाहरणं गोगर्भिणी इति। अत्र विशेष्यस्य पूर्वनिपातार्थम् इदं सूत्रम्। अन्यथा गर्भिणी इति जातिवाचकस्य पूर्वनिपातः स्यात् पोटायुवति इति सूत्रेण, अथवा विशेषणं विशेष्येण बहुलम् इति सूत्रेण वा समासे गर्भिणी इति शब्दस्य पूर्वनिपातः स्यात्। तन्मा भवतु इत्येतदर्थम् इदं सूत्रम् आरब्धम्। चतुष्पात् प्राणि विशेषः गर्भिणी इति शब्देन समस्यते इति। अत्र गोगर्भिणी इत्यत्र गर्भिणी च असौ गौश्च इति लौकिकविग्रहवाक्यं। गर्भिणी सु गोसु इति अलौकिकविग्रहवाक्यं। गर्भिणी सु गोसु इति स्थिते चतुष्पादो गर्भिण्या इति सूत्रेण समासे सुपोधातुप्रातिपदिकयोः इत्यनेन सुब्लुकि। इदानीं गो इति अयं शब्दः चतुष्पाज्जाति प्राणिविशेषः, चतुष्पाज्जाति प्राणिविशेषः वर्तते। प्रथमा विभक्त्यन्तेन सूत्रे चतुष्पादः इति निर्दिष्टं। तद्वाचकं पदं गो इति, अतः तस्य उपसर्जनसंज्ञायां पूर्वनिपातः गो गर्भिणी इति जाते। इदानीं विशिष्टात् प्रातिपदिकसंज्ञायां कृत्तद्धित इत्यनेन प्रथमा विभक्ति एकवचनविवक्षायां सोजस् इत्यादिना सूत्रेण सुप्रत्यये गोगर्भिणी सु इति जाते। परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः, द्वन्द्वे तत्पुरुषे च परपदस्य लिङ्गं तद्विशिष्टात् भवति। परपदस्य लिङ्गं स्त्रीलिङ्गम्, अतः तत् गोगर्भिणी इत्यस्मादपि इदानीं समासानन्तरं भवति। अतः स्त्रीलिङ्गे हलिङ्गाभ्यो दीर्घासुतस्य पृक्तं हल् इत्यनेन सुलोपे गोगर्भिणी इति रूपम्। अग्रे मयूरव्यंसकादयश्च इति सूत्रम्। मयूरव्यंसकादयः च इति पदच्छेदः द्विपदं सूत्रम्। मयूरव्यंसकादयः इति प्रथमा विभक्ति बहुवचनं, च इति अव्ययम्। मयूरव्यंसकः आदिः येषां ते
मयूरव्यंसकादयः। अत्रापि सहसुपा इति अनुवर्तते, विभाषा तत्पुरुषः इति च अधिक्रियते, पूर्वकालैकसर्वजरत् इति सूत्रा समानाधिकरणेन इति अनुवर्तते। एवञ्च मयूरव्यंसकादेश्च इति सूत्रस्य अर्थः एते निपात्यन्ते। मयूरव्यंसकादि कश्चन गणः, तत्र गणे यावन्तः शब्दाः पठिताः सन्ति ते निपात्यन्ते। अग्रे विस्तृततया अध्ययनं भवति अस्माकं। कृतसमासकार्याः निर्दिश्यन्ते इत्यर्थः। समासकार्यं सर्वं कृत्वा सिद्धं रूपं प्रस्तूयते इति। मयूरव्यंसकः, व्यंसकः नाम धूर्तः इत्यर्थः। मयूरव्यंसकः इत्यत्र व्यंसकश्चासु मयूरश्च इति लौकिकविग्रहवाक्यं, व्यंसकसु मयूरसु इति अलौकिकविग्रहवाक्यं, गुणवचनत्वात् व्यंसकशब्दस्य पूर्वनिपाते प्राप्ते वचनम्। विशेषणं विशेषेण बहुलम् इति सूत्रेण समासः प्राप्नोति। अत्र मयूरशब्दस्य पूर्वनिपातः अपेक्षितः, अतः तस्य मयूरशब्दस्य पूर्वनिपातनियमार्थम् इदं सूत्रम् आरब्धम्। व्यंसकसु मयूरसु इति अलौकिकविग्रहवाक्यं, मयूरव्यंसकादेश्च इति सूत्रेण समासः। समासे सति सुपो धातु इत्यनेन सुब्लुकि। अत्र मयूरशब्दस्य पूर्वनिपातः विशिष्टात् प्रातिपदिकसंज्ञा सु परवल्लिङ्गं द्वन्द्वतत्पुरुषयोः पुल्लिङ्गे वृत्ते विसर्गे मयूरव्यंसकः इति। अत्र कानिचन उदाहरणानि विशिष्टानि प्रदर्श्यन्ते। उच्चावचम् इति अनेन सूत्रेण उच्चावचम् इत्यत्र समासः विधीयते। तथा हि उदक्च अवाक्च इति विग्रहे, लौकिकविग्रहे उच्चावचम् इति रूपम्। अत्र उदक् इति शब्दस्य उच्च इति आदेशः अनेनैव सूत्रेण निपात्यते। एवम् अवाक् इति शब्दस्य अवचा इति आदेशः निपात्यते। एवञ्च उच्चवचम्, उच्चावचम्, उच्चावचम् नैकभेदम् इति अमरः, न एकभेदं, नैकभेदम्। एवम् अग्रे उदाहरणं निश्चप्रचम् इति। निश्चितञ्च प्रतिचञ्च इति। निश्चप्रचम्। निश्चित इति शब्दस्य निश्च इति आदेशः, प्रतिच इति शब्दस्य प्रच इति आदेशः। एवञ्च निश्चप्रच, निश्चप्रचम्, निश्चितञ्च प्रतितञ्च निश्चप्रचम्। नपुंसकलिङ्गे वर्तते, परवल्लिङ्गम् इत्यनेन परपदस्य लिङ्गम्। अकिञ्चनः, नास्ति किञ्चन यस्य सः उच्यते अकिञ्चनः इति। नास्ति किञ्चन यस्य सः अकिञ्चनः। न च इति अव्ययम् अप्यर्थे वर्तते, चन इति अव्ययम् अप्यर्थे वर्तते। नास्ति किमपि यस्य, नास्ति किमपि यस्य, यस्य किमपि नास्ति इत्यर्थे बहुव्रीहि समासः अत्र प्राप्तः। त्रिपदबहुव्रीहि, बहुव्रीहि समासः प्राप्तः। बहुव्रीह्यपवादतया त्रिपदस्तत्पुरुषः अनेन सूत्रेण निपात्यते। नास्ति न अस्ति, नास्ति किमपि यस्य इति नञः नकारस्य लोपश्च अत्र निपात्यते। नास्ति इति नकारस्य लोपः अ इति अवशिष्यते। न लोपो नञः इति तु अत्र न प्रवर्तते। कुतः इत्युक्ते किं शब्दस्य उत्तरपदत्वाभावात्। नास्ति किमपि इत्यत्र अस्ति इति पदं मध्ये अस्ति, अतः किं शब्दस्य साक्षात् नञः अव्यवहितपरत्वं नास्ति इति कृत्वा अत्र नलोपः, नलोपो नञः इति सूत्रेण न भवति, किन्तु निपातनात् अत्र नलोपः। समासचरमावयवखण्डे एव उत्तरपदशब्दस्य रूढित्वात्। अत्र किमिति उत्तरपदं न मध्ये अस्ति इत्यनेन व्यवहितत्वमस्ति। अतः अकिञ्चनः, नास्ति किमपि यस्य इति अकिञ्चनः।
किंचन इति निपात्यते अकिंचनः। कुतो अकुतो भयम् इत्यत्र कुतोपि भयमस्य नास्ति इति विग्रहः। कुतोपि कस्मादपि भयम् अस्य नास्ति इति विग्रहे न लोपः कुत इति वर्तते भय इति वर्तते अकुतो भयम्। बहुव्रीहि समासः प्राप्तः तदपवादतया अनेन सूत्रेण तत्पुरुषः। राजान्तरम् इति अग्रे अन्यः राजा इति विग्रहः। अन्यः राजा राजान्तरम् अत्र अन्तर शब्दः अन्यपर्यायः। तस्य स्थाने अन्तर इति शब्दस्य स्थाने अन्य शब्दः विग्रहवाक्ये ज्ञेयः। कुतः इत्युक्ते अयं नित्यसमासः इति उच्यते। नित्यसमासानां स्वपदविग्रहः न भवति। समासघटकीभूतद्वयोः पदयोः विग्रहः न भवति। अतः अन्यः राजा इति अन्यशब्दः अत्र प्रयुज्यते। किन्तु अन्तर इत्यस्मिन् अर्थे सः वर्तते। अन्य इत्यस्मिन् अर्थे अन्तर इति वर्तते। अतः समासघटकीभूतं पदम् अन्तर इति तत्तु समस्यते। विग्रहवाक्ये तु सः न स्यात्, तत्पदं न स्यात्। नित्यसमासत्वेन अस्वपदविग्रहः नित्यसमासत्वञ्च राजान्तरम् इत्यस्य व्याख्यानादेव ज्ञेयम्। कथं नित्यसमासः इति चेत् अत्र व्याख्यानादेव नित्यसमासत्वं ज्ञेयम्। अन्तरशब्दस्य परनिपातः। अग्रे वार्तिका गणसूत्राणि आख्यातम् आख्यातेन क्रियासातत्ये इति किञ्चित् गणसूत्रम्। आख्यातम् आख्यातेन, आख्यात इत्युक्ते तिङन्तम्, आख्यातेन इत्युक्ते तिङन्तेन इति। तिङन्तं तिङन्तेन समस्यते क्रियासातत्ये गम्यमाने। नाम पुनः पुनः क्रियायाः गम्यमाने, पौनःपुन्ये गम्ये, क्रियायाः पौनःपुन्ये गम्ये आख्यातम् आख्यातेन समस्यते। क्रियासातत्ये गम्ये तिङन्तं तिङन्तेन समस्यते सः तत्पुरुषः इति अस्य गणसूत्रस्य अर्थः। अश्नीत पिबत इति एवं सततं यत्र अभिधीयते। यत्र क्रियायाम् अश्नीत पिबत, यत्र अश्नीत अश भोजने भोजनम् एवं पिबत इति पानम्, एवं भोजनं करोति पिबति, भोजनं करोति पिबति, एवमेव सततं पुनः पुनः यत्र क्रियायां यत्र क्रिया दृश्यते तदुच्यते अश्नीत पिबता इति। अश्नीत पिबता अत्र सुबन्तत्वेपि असुबन्तत्वेपि समासः। यद्यपि तिङन्तमेतत् समासः सर्वदा सुबन्तेन सुबन्तयोरेव समासः भवति, किन्तु अत्र तिङन्तपदद्वयमस्ति। क्रियारूपस्य अन्यपदार्थस्य प्राधान्यात् स्त्रीत्वात् टाप्। क्रियारूप अन्यपदार्थः क्रियारूपः वर्तते, अतः अन्यपदार्थः क्रिया इति कृत्वा तत् स्त्रीलिङ्गे अस्ति इति कृत्वा अत्र विशिष्टात् टाप् प्रत्ययः भवति स्त्रीत्वविवक्षायाम्। अश्नीत पिबता इति। अत्र अशुभम् एवमेव पचत भृज्यता, पचति भृज्यति, पचत भृज्यता, पचत भृज्यत इति यत्र क्रियायाम् अभिधीयते सा पचत भृज्यता। खादत मोदता, खादत मोदत इति यत्र क्रियायाम् अभिधीयते पुनः पुन्येन खादनं मोदनं च दृश्यते सा खादत मोदता इत्युक्ते खादति मोदते, खादति मोदते, खादति हसति इत्यर्थः। एहीडादयो अन्यपदार्थे एतदपि गणसूत्रम्। अन्यपदार्थे ईहीडादयो निपात्यन्ते इति अस्य सूत्रस्य अर्थः। एहीडम् इत्यत्र एहि नाम आगच्छ, ईडे इत्युक्ते स्तौमि इत्यर्थः। ईडस्तुतौ आत्मनेपदे लट्लकारे उत्तमपुरुष एकवचने एहीति आगच्छ, ईडे इत्युक्ते स्तौमि। एहि ईडे इति विग्रहः। ईडे इति लुडुत्तमपुरुष एकवचनम्। ईट्टे ईडाते ईडते, ईक्षे ईडाथे ईड्ध्वे, ईडे ईड्वहे ईड्महे। डकाराद् एकारस्य ईडे इति डकारोत्तरवर्ति एकारस्य अक
अकारादेशः अ इति ईड इति जातम्। एहि एहीड इति नपुंसकलिङ्गे एहीडम्। एवमेव एहि वयम् एहि आगच्छ यौमि गच्छामि आगच्छ गच्छामि इति तत्र यौमि इत्यस्य स्थाने वय इति आदेशः निपात्यते। एहि वयम् इति मयूरव्यंसकादेश्च इति सूत्रस्यैव गणसूत्राणि इमानि भवन्ति। उद्धरोत्सृजा इत्यत्र उद्धर कोष्ठात् उत्सृजा इति नाम देहि इति यस्याम् उत्सृज इत्युक्ते देहि इत्यर्थः। उद्धर कोष्ठात् देहि इति यस्यां क्रियायां भासते सा उद्धरोत्सृजा सा क्रिया। उद्धमविधमा इति असातत्यम् इह पाठः सततम् अत्र नास्ति। पूर्वस्मिन् वार्तिके आख्यातेन क्रियासातत्ये इति वर्तते। तादृशक्रियासातत्ये पौनःपुन्यं क्रियायाः पौनःपुन्यं नास्ति चेदपि समासः भवतु इत्येतदर्थम् एहीडादयो अन्यपदार्थे इति गणसूत्रम् आरब्धम्। अग्रे जहि कर्मणा बहुलमाभीक्ष्णे च कर्तारञ्चाभिदधाति इति। जहि कर्मणा बहुलम् आभीक्ष्णे पौनःपुन्ये कर्तारञ्च अभिदधाति। जहि इत्येतत् कर्मणा बहुलं समस्यते। जहि इत्येतत् जहि इति हनधातोः लोट्लकार मध्यमपुरुष एकवचनं। हन्तु हतात् हतां घ्नन्तु जहि हतात् हतं हता हनानि हनाव हनाम इति भवति। जहि इत्येतत् कर्मणा बहुलं समस्यते आभीक्ष्णे गम्ये। समासेन चेत् कर्ता अभिधीयते। जहि जोडः इति उदाहरणम्। जोड इति कस्यचित् संज्ञा। जहि जोडम् जहि जोडनामकम् जहि जोडनामकम् इति आभीक्ष्णेन यः आह पौनःपुन्येन यः आह इत्युक्ते कर्ता उच्यते। यः आह सः जहि जोडः। जहि जोडम् इति यः वदति सः जहि जोडः। अत्र पश्यतु जहि इति वर्ते अस्ति कर्मणा जोडम् इति कर्म अस्ति पौनःपुन्यमस्ति जहि जोडम् इति पुनः पुनः उच्यते। कर्तारञ्च अभिदधाति यः आह सः कर्ता सः उच्यते कर्ता जहि जोडः इति। एवं जहि स्तम्भः जहि स्तम्भम् इति यः आह सः जहि स्तम्भः। अत्र तिङन्तं सुबन्तेन समस्यते। अग्रे ईषदकृता ईषद् अकृता इति पदच्छेदः द्विपदं सूत्रम्। ईषत् इति अव्ययम् अकृता इति अकृत् इति शब्दस्य तृतीया विभक्ति एकवचनं। न कृत् अकृत् तेन अकृता। सहसुपा इति सूत्रम् अधिक्रियते। विभाषा तत्पुरुषः इति च अधिक्रियते। ईषत् शब्दः अकृदन्तप्रकृतिकसुबन्तेन समस्यते सः तत्पुरुषः इत्यर्थः। उदाहरणम् ईषत् पिङ्गलः इति। ईषद् गुणवचनेनेति वाच्यं वार्तिकं पठितमस्ति अत्र सूत्रे। अस्य वार्तिकस्य कः अर्थः इति चेत् ईषदकृता इति सूत्रे अकृता इति अनुक्त्वा तस्य स्थाने गुणवचनेन इति वक्तव्यम् इति। एवञ्च ईषद्गुणवचनेन इति सूत्रं कर्तव्यमासीत् सूत्रकारेण इति वार्तिककारः शिक्षते। अस्य सूत्रस्य उदाहरणम् ईषत् पिङ्गलः। ईषत् पिङ्गलः इत्यत्र ईषत् पिङ्गलः इति लौकिकविग्रहवाक्यम्। ईषच्चासु पिङ्गलश्च इति न अयं समानाधिकरणसमासः न। ईषत् सु पिङ्गलसु इति अलौकिकविग्रहवाक्यम्। अत्र पश्यतु ईषत् इति पूर्वपदमस्ति पिङ्गल इति उत्तरपदमस्ति। पिङ्गल इति गुणवाचि वर्णवाचकाः ये शब्दाः सन्ति ते सर्वेपि गुणवचनाः गुणवाचकाः इति कथ्यन्ते। गुणद्रव्याश्रयत्वं गुणस्य सामान्य लक्षणम्। अस्माकं मते गुणवाचकलक्षणमस्ति सत्त्वे निविशते अप इति पृथक् जातिषु दृश्यते आदेयश्च क्रियाजश्च स्वसत्त्वप्रकृतिर्गुणः इति।
ईषत्सु पिङ्गलसु ईषदकृता इति सूत्रेण समासः। अत्र सुपोधा समासानन्तरं सुपोधातु प्रातिपदिकयोः इति सुब्लुकि ईषत् पिङ्गल इति जातम्। अत्र ईषत् इति प्रथमा विभक्त्यन्ते निर्दिष्टम्, अकृता इति तृतीया विभक्तो वर्तते, अतः ईषद् इत्यस्य उपसर्जनसंज्ञायां पूर्वनिपाते ईषत् पिङ्गल। विशिष्टात् कृत्तद्धित इत्यनेन प्रातिपदिकसंज्ञायां सोजस् इत्यनेन सुबुत्पत्तौ ईषत् पिङ्गलसु इति जाते। परवल्लिङ्गं द्वन्द्व तत्पुरुषयोः इत्यनेन परपदस्य लिङ्गं पुल्लिङ्गमस्ति, अतः विशिष्टादपि पुल्लिङ्गे ऋत्वे विसर्गे ईषत् पिङ्गलः इति रूपं सिद्ध्यति। ग्रहकार्यं चतुष्पादो गर्भिण्या इत्यत्र चतुष्पादः इति कस्यां विभक्तौ कस्मिन् वचने वर्तते। द्वितीयः प्रश्नः गोगर्भिणी इति रूपं साधयत। तृतीयः प्रश्नः मयूरव्यंसकादेश्च इति सूत्रे विद्यमानानि गणसूत्राणि विलिख्य तेषाम् अर्थञ्च विलिख्य उदाहरणानि प्रदर्शयत। चतुर्थः प्रश्नः ईषदकृता इति सूत्रस्य कः अर्थः। मुनित्रयं नमस्कृत्य तदुक्तेः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते।